संस्कृत पाठशालायां भवतां सर्वेषां समुपस्थितानां स्वागतं कुर्मः। तत्रादौ अस्माकं परिचयः। मम नाम रमाकान्त पाण्डेयः। अहं काशीतः समागतोऽस्मि। काश्यां कश्चन विशिष्टः विश्वविद्यालयः यस्य नाम काशी हिंदू विश्वविद्यालयः। तस्मिन् विश्वविद्यालये व्याकरणविभागे अहं नियुक्तः सन् व्याकरणम् अध्यापयामि। सम्प्रति सम्बोधनाद्यष्टकस्य क्रियान्वये एव साधुत्वम् इति विषयम् आश्रित्य वयम् अवश्यं पठामः। तत्र कानि कानि तत्त्वानि सन्ति, येषां तत्त्वानां क्रियान्वये एव साधुत्वं भवति। यदि धातोः अर्थः क्रिया न स्यात्, व्यापारः न स्यात्, फलमात्रं धात्वर्थः स्यात्, तर्हि इमानि तत्त्वानि सन्ति येषां तत्त्वानां सिद्धिः व्यापारमन्तरा न भविष्यति। तत्र परिगणनरूपेण आचार्यः निर्दिशति। संबोधनान्तं कृत्वोऽर्थः कारकं प्रथमोवतिः धातु संबंधाधिकार असमस्तनय इति इमानि तत्त्वानि सन्ति येषां तत्त्वानाम् अन्वयः व्यापारे भवति। व्यापारमन्तरा एतेषां सिद्धिः तत्र भवितुर्नार्हति। तत्र प्रथमं तत्त्वमस्ति संबोधनान्तं। संबोधनादि सर्वेष्वपि विषयेषु तत्र अध्ययनं वयं करिष्यामः इति सर्वं प्रस्तावितं संकल्पितं च अस्ति। प्रत्येकं विषयम् आश्रित्य विचारान् अत्र उपस्थापयिष्यामः। सावधानेन सर्वे शृण्वन्तु। अस्यां कक्षायां तत्र इदं विचार्यमस्ति यत् संबोधनान्तस्य पदस्य साधुत्वं, संबोधनान्तस्य पदार्थस्य कुत्र अन्वयः भवति, कुत्र अन्वये कृते संबोधनान्तार्थस्य तत्र साधुत्वं भवति। तत्र उदाहरणरूपेण वयं पठामः, हे राम मां पाहि इदं वाक्यं तत्र गृहीतं भवति। हे राम मां पाहि इदं वाक्यं संबोधनपदघटितं वाक्यमस्ति। हे राम इति संबोधनान्तं पदं राम शब्दोत्तर संबोधने च इति सूत्रेण प्रथमा विभक्तिः समागता विद्यते। न श्रूयते सुविभक्तिः एकवचनं संबुद्धि इति सूत्रेण तस्य संबुद्धि संज्ञा। एङ् ह्रस्वात् संबुद्धेः इति सूत्रेण तस्याः संबुद्धेः लोपः भवति इति कृत्वा तत्र हे राम इत्याकारकं संबोधनान्तं पदं तत्र इदानीं विद्यते। हे इति पदस्य प्रयोगः केवलं संबोधनं द्योतयितुमेव विद्यते। इदं पदं संबोधनान्तम् इति बोधयितुं हे पदस्य प्रयोगः अस्माभिः क्रियते, अन्यथा तस्यापि कश्चन उपयोगः नास्ति। केवलम् इदं पदं संबोधनपदम् इति द्योतनाय हे भो इत्यादि पदानां प्रयोगः लोकव्यवहारे अस्माभिः क्रियते। तत्र इदं विचारणीयं यत् हे राम इत्यत्र रामोत्तर जायमाना या प्रथमा विभक्तिः संबोधने च सूत्रेण विद्यते, तस्याः विभक्तेः अर्थः कः, प्रकृतिप्रत्यार्थयोर्मध्ये अन्वयः कथं सम्भवति, पुनः संबोधन विभक्त्यर्थस्य कुत्र अन्वयः, केन सम्बन्धेन अन्वयः इति सर्वं तावद् अत्र प्रस्तावितं विद्यते। अत्र संबोधन च सूत्रेण या विभक्तिः समागता तस्याः अर्थः विद्यते अभिमुखी भावः। अभिमुखी भवनं संबोधन विभक्तेः अर्थः। अभिमुखी भवनं संबोधन पद प्रयोक्ता यः कश्चित् भवति तदुच्चरित शब्द प्रयोग रूप व्यापारेण अभिमुखी भवनम् उत्पद्यते संबोध्यमाने पदार्थे। यथा कश्चन जनः हे राम इति उच्चारयति प्रयुङ्क्ते, तत्
उच्चरितं हेराम इत्याकारकं शब्दस्वरूपं श्रुत्वा संबोध्यमाने रामपदार्थे अभिमुखी भवन रूपं फलं तत्र उत्पद्यते। तस्मात् अभिमुखी भवनानुकूल व्यापारः इति कुत्रचित् संबोधन विभक्तेः अर्थः तावत् लिखितो भवति। व्यापारः कः? हेराम इत्याकारक शब्द प्रयोग रूप व्यापारः, आहोषित अन्यः कश्चन व्यापारः, किन्तु शब्द प्रयोग रूपः व्यापारः सर्वत्र गृहीतो भवति। तेन व्यापारेण संबोध्यमाने पदार्थे अभिमुखी भवनं तावत् दृष्टं भवति, उत्पन्नं भवति। तस्मात् सिद्धमिदं यद् रामोत्तरे जायमाना या प्रथमा विभक्तिः तस्याः अर्थः अभिमुखी भवनम्। अभिमुखी भवनम् इत्यस्य अर्थः अभिमुखी भावः, न अभिमुखः अनभिमुखः। अनभिमुखः अभिमुखः संपद्यते इति अभिमुखी भावः। यः अभिमुखः नासीत्, यः अर्थः आभिमुख्यं न प्राप्तं, किन्तु हेरामिति शब्द प्रयोगं श्रुत्वा तत्र आभिमुख्यम् आगतं। तर्हि अभिमुखी भावः यः संबोधन विभक्तेः अर्थः तस्य अर्थस्य अन्वयः कुत्र भवति? प्रकृत्यर्थे अथवा प्रकृत्यर्थस्य प्रत्यार्थे वा? तत्र कैश्चित् वैयाकरणैः एवमुच्यते यत् संबोधन विभक्तेः यः अर्थः अभिमुखी भावरूपः भवनं रूपम् अर्थः, सः अर्थः प्रकृत्यर्थे विशेषणतया तावद् अन्वितो भवति। कथं? तत्र प्रमाणम् आगच्छति। संबोधने च इत्याकारकं यत् सूत्रं, तस्य सूत्रस्य व्याख्यावसरे भट्टनागेशः सूत्रार्थं करोति। तत्र वर्तमानात् प्रातिपदिकात् प्रथमा इति। तत्र शब्दस्य अर्थः अभिमुखी भावः। अभिमुखी भावरूपे अर्थे वर्तमानात् प्रातिपदिकात्, तर्हि अभिमुखी भावरूपः अर्थः प्रातिपदिके तावद् विशेषणतया विद्यते इति। न हि प्रातिपदिकात् अभिमुखी भावे अर्थे या विभक्तिः आगच्छति तस्याः विभक्तेः अर्थः विशेष्यतया तावत् प्रतीयमानः। तत्र वर्तमानात् इति कथनेन संबोधन विभक्तेः यः अर्थः सः अर्थः विशेषणतया प्रकृत्यर्थे रामादिपदार्थे अन्वितो भवति। तस्मात् अभिमुखी भवत् राम इति हे राम इत्यस्य अर्थः। तर्हि अभिमुखी भवद राम यः संबोधनान्तस्य पदस्य यः अर्थः अभिमुखी भवत् राम इति, तस्य प्रत्यार्थ विशिष्टस्य प्रकृत्यर्थस्य कुत्रान्वयः? तदा आचार्याणाम् अयं संवादः यत् एतस्य अभिमुखी भवत राम पदार्थस्य क्रियायामेव अन्वयः, व्यापारे अन्वयः। यदि तत्र व्यापारः व्यापारबोधकं पदं न स्यात्, क्रिया न स्यात्, धातुपदप्रयोगः न स्यात्, तर्हि संबोधनविभक्त्यन्तार्थस्य अन्वयः एव न स्यात्। अनन्वये तस्य पदस्य प्रयोगः, तस्मात् संबोधनविभक्तेः साधुत्वं न स्यात् अन्वयाभावात्। तर्हि हे राम मां पाहि इत्यत्र उद्देश्य विधेय भावेन स्वनिष्ठ उद्देश्यता निरूपकत्वेन अभिमुखी भवत राम पदार्थस्य रक्षणक्रियायाम् अन्वयो भवति। रक्षणक्रिया विधेयभूता क्रिया हे रामिति संबोधन विभक्त्यन्तार्थः उद्देश्यभूतः पदार्थः, उद्देश्यभूतस्य पदार्थस्य विधेयभूतायां क्रियायाम् उद्देश्य विधेयभावेन उद्देश्यता निरूपित विधेयत्वेन उद्देश्यता निरूपकत्वेन वा तत्र क्रियायाम् अन्वयः। तर्हि अभिमुखी भवत रामोद्देश्यकं त्वत्कर्तृकं प्रेरणाभिषयीभूतं यद्दर्शनं, तादृशे दर्शनभूते व्यापारे संबोधन विभक्त्यन्तार्थस्य अन्वये संबोधन विभक्त्यन्तस्य साधुत्वं भवति। यदि एवं भूतः अन्वयः न स्यात् तर्हि संबोधन विभक्त्यन्तस्य साधुत्वं न स्यात्। अतएव भर्तृहरिः निरूपयति संबोधन पदं यच्च क्रियायां विशेषणं ब्रजानि देवदत्तेति निघातोऽत्र तथा सति। क्रियायाः अन्वये संबोधन विभक्त्यन्तार्थस्य क्रियायाम् अन्वये फलं किमस्ति? तदा भर्तृहरिः
तत्फलं निरूपयति निघातोत्र तथा सति। यदि क्रियायाम् अन्वयः संबोधन विभक्त्यन्तस्य क्रियते तदा निघातः सिद्ध्यति। अतिगन्तात् पदात् तिगन्तं पदं निहन्यते तिङतिगः सूत्रेण आमन्त्रितस्य वा सूत्रेण निघातः इति सिद्ध्यति। तर्हि संबोधनपदं यच्च क्रियायाम् अन्वितं भवति ब्रजानि देवदत्तेति निघातोत्र तथा सतीति। संबोधनस्यापि लक्षणं तैः कृतं सिद्धस्याभिमुखी भावं मात्रं संबोधनं विदुः प्राप्ताभिमुख्यो ह्यर्थात्मा क्रियासु विनियुज्यते। यदि क्रियासु विनियोगः संबोधन विभक्त्यन्तार्थस्य न स्यात् तर्हि एतस्य संबोधन विभक्त्यन्तस्य अनन्वयात् साधुत्वं न स्यात्। अतः सिद्धस्य अभिमुखी भावं मात्रं संबोधनं विदुः। सिद्धस्य ज्ञातस्य यः संबोध्यता अवच्छेदकरूपेण ज्ञातपदार्थः भवति स एव संबोध्यः भवति। यदि यस्य कस्यचित् जनस्य यस्य कस्यचित् पदार्थस्य ज्ञानमेव नास्ति तदा तम उद्दिश्य क्रियायाः प्रयोगः कथं करिष्यते। अतः जमुद्दिश्य क्रियायाः प्रयोगः निश्चितः तस्य उद्देश्यभूतस्य पदार्थस्य प्रथमं ज्ञानम् अपेक्षितम्। अतः तत्र सिद्धस्याभिमुखी भावो मात्रं संबोधनं विदुः। वैयाकरणाः विदुः सिद्धस्य अभिमुखी भावमात्रं संबोधनं सिद्धस्य अभिमुखी भावमात्रं सिद्धस्य ज्ञातस्य अभिमुखी भावमात्रं यत् तत्संबोधनम् अयं संबोध्यः जनः अर्थात्मा प्राप्ताभिमुख्यः। यदि आभिमुख्यं प्राप्तं भवति संबोध्यमानं पदार्थतत्त्वं तदा एतस्य पदार्थतत्त्वस्य संबोध्यमानस्य पदार्थस्य विनियोगः अवश्यं क्रियायामेव भवति। यदि क्रियायाम् एतस्य विनियोगः न विद्यते तर्हि संबोधनस्य क्वचिदपि साफल्यं नास्ति, सर्वथा नैष्फल्यमिति। तस्मात् धातोः व्यापारवाचकत्वम् अङ्गीकर्तव्यम् इति कौण्डभट्टस्य सन्देशः। जैः कैश्चित् नैयायिकैः प्राचीनव्यैः आहोषित मीमांसकैः एवम् उच्यते फलमात्रं धात्वर्थः व्यापारः आख्यातार्थः आहोषित आक्षेपलभ्यः एवं भूतः यः संवादः तैः दार्शनिकैः उपस्थाप्यते तर्हि व्यापारवाचकत्वमन्तरा कथं तस्य संबोधनान्तस्य पदस्य पदार्थस्य वा क्रियायां विनियोगः क्रियायाम् अन्वयः भविष्यति। तत्र व्यापारः एव अर्थः न स्यात्, धातोः फलमात्रम् अर्थः। तर्हि अन्वयाभावात् संबोधन विभक्त्यन्तार्थस्य प्रयोगः विभक्त्यन्तार्थबोधकस्य पदस्य प्रयोगः सर्वथा अप्राप्तः स्यात्। तस्माद् अवश्यम् एतद्भियैव एतद्रीत्यैव अवश्यं तत्र व्यापारस्य धातुवाचकत्वं धातोः व्यापारवाचकत्वं व्यापारस्य धातुवाच्यत्वं वा अवश्यम् अभ्युपेयम् इति प्रथमं तावद् क्रियान्वये एव साधुत्वम् इति विषये प्रथमं तत्त्वं तत्र अस्माभिः निरूपितम् अस्माभिः श्रुतं ज्ञातं च। द्वितीयं संबोधनान्तं कृत्तोर्थाः। द्वितीयं तावद् तत्त्वं तैः उपस्थापितम्। अत्र अस्माकं विवेचने यत् कृत्तोर्थाः ये प्रत्ययाः सन्ति, यद्यपि कृत्तोर्थाः इत्यत्र बहुवचनं तत्र प्रयुक्तं भवति, बहुवचनस्य आवश्यकता एव न दृश्यते। कथमिति कृत्तोर्थाः इति कृत्तोर्थबोधकं प्रत्ययद्वयमेव। संख्यायाः क्रियाभ्यावृत्तिगणने कृत्सुच् प्रत्ययः कृत्तोर्थः, किञ्च द्वित्री चतुर्भ्यां सुच् इति सुच् प्रत्ययः कृत्तोर्थः। तर्हि कृत्तोर्थे द्वौ प्रत्ययौ तावत् प्राप्तौ भवतः किमर्थं तावत् कृत्तोर्थाः इति बहुवचनान्तस्य प्रयोगः आचार्यैः कृतः। तदा पठामः यत् प्रयोगबाहुल्याभिप्रायेण, यतोहि कृत्तोर्थबोधकाः प्रत्ययघटिताः अनेके प्रयोगाः तावद् प्राप्यन्ते। तदनुसारम् आचार्यैः कृत्तोर्थाः इति बहुवचनान्तस्य प्रयोगः कृतः। तर्हि कृत्तोर्थस्य अन्वयः कुत्र भवति? क्रियायामेव भवति। यथा कृत्तोर्थ प्रत्ययस्य विधायकं सूत्रं क्रिया संख्यायाः क्रिया अभ्यावृत्तिगणने कृतसुच्
इति कृतसुच प्रत्ययः कृतोर्थे आगच्छति। कृतोर्थः कः? क्रिया अव्यावृत्तिः। क्रिया अव्यावृत्तिः स एव कृतोर्थः। तर्हि संख्यायाः यदि संख्याबोधकं पदं क्रिया अभ्यावृत्ति गणनायां विद्यते, क्रियायाः पुनर्पुनर्जन्म एव अभ्यावृत्तिः, तद्गणनायां यदि संख्याबोधकं पदं विद्यते तदा अवश्यं संख्याबोधकात् प्रातिपदिकात् तत्र कृतसुच प्रत्ययः आगच्छति। तर्हि का च क्रिया? यस्याः क्रियायाः पुनर्पुनर्गणना तावदपेक्षिता भवति सा क्रिया अवश्यं तावत् स्वीकर्तव्या। सा क्रिया व्यापारत्वेन अविधीयमाना, साध्यत्वेन अविधीयमाना भवति। यथा पंचकृत्वो भुङ्क्ते, अत्र भुजिक्रिया विद्यते। भुजिक्रियायाः गणना वारं वारं क्रियते। तर्हि पंचनित्याकारकं नान्तं संख्याबोधकं पदं तत्र पंचसंख्योत्पत्तौ विद्यते इति। पंचसंख्योत्पत्तिः पंचसंख्योत्पत्ति विशिष्टा वर्तमानकालिकी भुजिक्रिया इति। तर्हि पंचसंख्योत्पत्ति विशिष्टा वर्तमानकालिकी भुजिक्रिया इत्यत्र कृतसुच प्रत्ययस्य संख्योत्पत्ति रूपस्य कृतसुच प्रत्ययः अर्थः संख्योत्पत्तिरूपः अर्थः, तस्य कृतसुच प्रत्ययस्य अर्थस्य अन्वयः भुजिक्रियायां भवति। व्यापारे, भोजनरूपे व्यापारे भवति। यदि भुजिक्रियायाः भुज धातोः अर्थः व्यापारः एव नास्ति भवतां मते, तदा विचारणीयं सर्वैः यत् कथं तस्य प्रत्ययस्य साधुत्वं भविष्यति। यतोहि सः प्रत्ययः तत्रैव आगच्छति यदा तदर्थस्य तदर्थः वा क्रियायां सम्बद्धः स्यात्। यदि व्यापारः एव धातुवाच्यः न स्यात् तर्हि कृतसुच प्रत्ययस्य यः पुनः पुनः अभ्यावृत्तिरूपः, पुनः पुनः उत्पत्तिरूपः, पंचसंख्योत्पत्तिरूपः यः कृतसुच प्रत्ययार्थः, तस्य प्रत्ययस्य अर्थस्य क्रियायाम् अन्वयाभावे तत्र पंच कृत्वो भुङ्क्ते, द्वि भुङ्क्ते, त्रिः भुङ्क्ते, चतुर्भुङ्क्ते इत्यादि प्रयोगाणां सर्वथा सिद्धिः स्यात्। अतः अवश्यं सर्वैरपि दार्शनिकैः मीमांसकप्रभृतिभिः इदं स्वीकार्यम् अभ्युपेयं यत् धातोः अर्थः व्यापारः फलञ्च, न केवलं फलमात्रं धात्वर्थः। फलमात्रधात्वर्थस्वीकारे एते प्रयोगाः सर्वथा असिद्धाः भविष्यन्ति। तस्मात् अवश्यं तत्र व्यापारः स्वीकर्तव्यः इति संबोधनाद्यष्टके तत्र द्वितीयं तावद् अष्टकेषु द्वितीयं तावत् तत्त्वम् इदानीं तत्र अस्माभिः अधीतं। पुनः कौण्डभट्टः तत्र धातोः व्यापारवाचकत्वे उपस्थापयति संबोधनान्तं कृत्तोर्थाः कारकं प्रथमोवतिः। तर्हि कारकं, तर्हि यदि धातोः अर्थः व्यापारः न स्यात्, कारकत्वव्यवहारः एव न स्यात्, कारकाणाम् अन्वयः कुत्र भवति? कारकाणाम् अन्वयः क्रियायां भवति। कारकस्य आकांक्षा जन्यां क्रियां प्रति वर्तते। जन्यायाः क्रियायाः आकांक्षा स्वकीयं जनकं कारकं प्रति वर्तते। अतः जनकं जन्यम् आकांक्षते, जन्यञ्च जनकम् आकांक्षते। परस्परं जन्य जनक भाव रूप आकांक्षा क्रिया कारकयोर्मध्ये विद्यते। यदि धातुवाच्या क्रिया न स्यात् तर्हि इदं कर्तृकारकम्, इदं कर्मकारकम् इत्यादि व्यवहारः कथं संगच्छेत्? तत्र कारकशब्दस्य विश्लेषणं तत्र आचार्यैः कृतं। किन्नाम कारकं, कारकस्य स्वरूपं किमस्ति? तदा सर्वप्रथमं भगवान् सूत्रकारः पाणिनिः कारकं बोधयितुं सूत्रं निर्माति। तच्च इदं कारके इति। कारके इति अधिकारसूत्रं, संज्ञाधिकारसूत्रं, संज्ञाबोधकम् इदं पदं, किन्तु एतस्य अधिकारः उत्तरोत्तरं तावद् गच्छति। तर्हि संज्ञाभूतं यत् कारके इति पदं तत्र प्रथमार्थे सप्तमी इति एकः पक्षः, प्रथमार्थे सप्तमी विद्यते इति। तर्हि प्रथमार्थे सप्तमी, तस्मात् एतस्य अर्थः कारकमिति। यथा द्वन्द्वे च इति सूत्रे द्वन्द्वे इति सप्तमी प्रथमार्थे भवति, द्वन्द्वे च इत्यस्य अर्थः द्वन्द्वः, सर्वनामसंज्ञको न भवति,
तथैव कारके इति सूत्रस्य तात्पर्यं कारकमिति। अतएव तत्तद् सूत्रवृत्तिषु कारकं सत्कर्म संज्ञकं भवति, कारकं सत्करण संज्ञकं भवति, कारकं सद् अपादान संज्ञकं भवति इत्यादि वृत्तिषु तावत् व्यवहारो मिलति। तत्र यदि कारकं तावत् प्रथमार्थे सप्तमी तर्हि किमर्थं महती संज्ञा क्रियते, लघ्वी संज्ञा क्रियताम्? तस्मात् भाष्यकारः वदति अन्वर्थः च इयं संज्ञा। अन्वर्थः कः? तदा व्युत्पादयति करोति इति कारकम्। करोति इति कारकम् इत्यस्य तात्पर्यं क्रियां निष्पादयति, क्रियां जनयति इति नागेशभट्टः भाष्य तात्पर्यम् अवधारयति। तर्हि क्रियां निष्पादयति यत्तत् कारकं, तस्मात् क्रिया निष्पादकत्वं कारकत्वं। कारकेषु क्रिया निष्पादकता विद्यते, निष्पादकत्वं नाम जनकत्वं, तर्हि क्रिया जनकता विद्यते, तस्मात् क्रियाजनकत्वं कारकत्वम् इति लक्षणं तावत् आगच्छति। किंच करोति क्रियाम् अन्वयति यत्तत् कारकं, यदि करोति शब्दस्य स्वारस्यम् एवं तावद् अनुभूयते कैश्चिद् विद्वद्भिः, तदा क्रियान्वयित्वं कारकत्वम् इदमपि आगच्छति। केवलं भाष्यकृतः करोति इत्युक्तं, किन्तु करोति इत्यस्य किं स्वारस्यं? यदि करोति इत्यस्य स्वारस्यं क्रियाम् अन्वयति तदा क्रियान्वयित्वं, यदि करोति इत्यस्य स्वारस्यं क्रियां निष्पादयति तदा क्रियाजनकत्वं। तस्मात् कारकस्य लक्षणद्वयं तावत् भाष्य स्वारस्यात् आगच्छति, क्रिया निष्पादकत्वं क्रियान्वयित्वम् इति कारकस्य लक्षणद्वयम् आगच्छति। तर्हि कारकस्य लक्षणकोक्षौ क्रियायाः प्रवेशः। यदि धातुवाच्यः व्यापारः, धातुवाच्या च क्रिया न स्यात् तर्हि कस्य इदं जनकं स्यात्, कस्य व्यापारस्य इदं जनकं स्यात्? व्यापाराभावे तस्य अजनकत्वेन एतेषु कारकत्व व्यवहारः सर्वथा असंगतः स्यात्। अतः तर्हि अवश्यं तावत् धातुवाच्यः व्यापारः स्वीकर्तव्यः। एवं रीत्या तत्र इमानि कारकाणि षट् भवन्ति। कैश्चित् आधुनिकैः एवं संकलनं कृतं। कर्ता कर्म च करणं च संप्रदानं तथैव च अपादानाधिकरणम् इत्याहुः कारकाणि षट्। अयं पाठः कुत्रचित् मिलति। अपादानाधिकरणेत्याहुः कारकाणि षट् इत्यपि पाठः क्वचित् मिलति। तर्हि कर्ता कर्म च करणं च संप्रदानं तथैव च अपादानाधिकरणे इत्याहुः कारकाणि षट् इति षट् कारकाणि कैश्चित् संगृहीतानि, पद्येन तावत् संगृहीतानि। तत्र प्रथमं कारकं कर्तृकारकं। कर्ता कः भवति? यः करोति। किं करोति? क्रियां करोति। तर्हि क्रिया अपेक्षिता अस्ति। अतएव तत्र कर्तुः लक्षणं भगवान् सूत्रकारः करोति स्वतन्त्रः कर्ता। तत्र स्वातन्त्र्यं पारिभाषिकं, तच्च प्रकृतधातुपात्रप्रधानीभूत व्यापाराश्रयत्वरूपं यत् स्वातन्त्र्यं तदेव कर्तृत्वम्। अतएव यद्वृत्तिव्यापारस्य यत् कारकवृत्तिव्यापारस्य स्वातन्त्र्येण विवक्षा क्रियते तस्यैव कारकत्वं भवति। यथा देवदत्तः काष्ठैः स्थाल्याम् ओदनं पचति, तदा यदि काष्ठेपि व्यापारः, काष्ठैः इति काष्ठकरणमपि करणकारकमपि व्यापारम् उत्पादयति, तत् स च व्यापारः ज्वलनरूपव्यापारः। यदि ज्वलनरूपव्यापारस्य स्वातन्त्र्येण विवक्षा अस्माभिः क्रियते तदा काष्ठानि पचन्ति इति वाक्यप्रयोगः। अस्थाल्याम् आधानरूपव्यापारः, आधानरूपव्यापार स्वातन्त्र्येण विवक्षा क्रियते तदा अस्थाली पचति इति प्रयोगः। किन्तु क्वचिदपि इदं विज्ञेयं, सावधानेन इदं श्रोतव्यं यत् क्वचिदपि अपादानवृत्तिव्यापारस्य संप्रदानवृत्तिव्यापारस्य क्वचिदपि स्वातन्त्र्येण विवक्षा न भवति। विप्राय गां ददाति इत्यत्र विप्रः गां ददाति इति प्रयोगः न भवति। विप्रवृत्तिव्यापारस्य स्वातन्त्र्येण विवक्षा न भवति। धावतो अश्वात् पतति इत्यत्र अश्वोपि अश्वकारकम् अपादानकारकमपि व्यापारजनकं, किन्तु अश्ववृत्तिव्यापारस्य स्वातन्त्र्येण विवक्षा न भवति। तस्मात् अश्वात् पतति इति अश्वो पतति इति प्रयोगो न भवति। विप्राय ददाति इत्यस्मिन्नर्थे विप्रो ददाति इति प्रयोगो न भवति। तस्मात् विवक्षा कस्य कस्य व्यापारस्य कर्तव्या विवक्षा इति तावत् निश्चितम् अस्ति।
क्रिय धातु घटितानि जानि जानि कारकाणि तत्तत् कारकवृत्ति व्यापारस्य स्वातंत्र विवक्षा अपादान संप्रदान क्रिय धातु घटितं कारकं नास्ति, अतः तद्वृत्ति व्यापारस्य स्वातंत्र्येण विवक्षा न भवति। अतः धातुवाच्य व्यापारः अवश्यं स्वीकर्तव्यः। न स्वीक्रियते चेत् तदा कारकस्य कारकत्व व्यवहारः न स्यात्, कारकेषु कारकत्व व्यवहारः न स्यात्। एवमेव प्रथमो वतिः इत्यत्र वति प्रत्ययः विधायकं सूत्रद्वयं विद्यते। तेन तुल्यं क्रिया चेदवतिः तत्र तस्यैव, अतएव तत्र तस्यैव इति सूत्रेण विहितस्य वति प्रत्ययस्य ग्रहणं न स्यात्। अतएव कौण्डभट्टः प्रथमो वतिः इत्यत्र विशेषणं ददाति, विशेषणं तैः उपन्यस्यते, प्रथम इति विशेषणं दीयते। प्रथमो वतिः, प्रथम इति वति प्रत्यय विशेषणं, प्रथमो वतिः इत्यस्य सिद्धिः इत्यस्य साधुत्वं क्रियान्वयित्वेव भवति। यदि व्यापारः न स्यात् धातुवाच्यः तर्हि प्रथमस्य वतेः साधुत्वमेव न भविष्यति। तर्हि प्रथमवति प्रत्यय विधायकं सूत्रं तेन तुल्यं क्रिया चेदवति, तेन तुल्यं क्रिया चेदवतिः इति सूत्रस्य अर्थः तत्तत् प्रागत्पदिक प्रकृतिक तृतीयान्तात् सुबन्तात् क्रियागत तौल्ये वति प्रत्ययः भवति। तर्हि क्रियागतं तौल्यं तत्र अपेक्षितमस्ति। यथा ब्राह्मणवत् क्षत्रियः अधीते, तर्हि ब्राह्मणवत् क्षत्रियः अधीते इत्यत्र ब्राह्मण इति पदार्थः उपमानबोधकः, क्षत्रियः उपमेयबोधकः। तर्हि न हि ब्राह्मणस्य तौल्यं क्षत्रिये अपितु ब्राह्मणकर्तृकं यदध्ययनं तत्सदृशं क्षत्रियकर्तृकम् अध्ययनं। तर्हि क्रियागतम् अत्र तौल्यम् अध्ययनरूपः यः व्यापारः तस्मिन् व्यापारे तत्र तौल्यमस्ति। यदि धातोः व्यापारवाचकत्वं न स्यात्, अधीते तत्र इङ् धातोः व्यापारवाचकत्वं न स्यात्, तर्हि ब्राह्मणकर्तृक अध्ययनसदृशं क्षत्रियकर्तृकम् अध्ययनम् इति शाब्दबोधः कथम् आगच्छेत्। कथञ्च वति प्रत्ययः आगच्छेत्, वति प्रत्ययः न स्यात्, तर्हि ब्राह्मणवत् क्षत्रियः अधीते इति वाक्यस्य प्रयोगः एव न स्यात्। अतः ब्राह्मणकर्तृकं यद् अध्ययनं तत्प्रतियोगिकं यत् सादृश्यं तदवत् क्षत्रियकर्तृकम् अध्ययनम् इति शाब्दबोधः। तर्हि वति प्रत्यय समभिव्याहारे उपमानवाचकानां पदानां तत्कर्तृक तत्कर्म क्रियायां तत्र लक्षणा भवति। तर्हि ब्राह्मणपदं वति प्रत्यय समभिव्याहारे तत्कर्तृके अध्ययने लाक्षणिकं, तस्मादेव अत्र वतिः प्रत्ययः आगच्छति। यदि ब्राह्मणवृत्तिव्यापारः ईङ् धातुवाच्यः न स्यात् तर्हि क्रियागततौल्याभावात् वति प्रत्ययस्य निष्पत्तिः न स्यात्, ब्राह्मणवत् क्षत्रियः अधीते इति वाक्यप्रयोगः न स्यात्। अवश्यं तस्मात् धातुवाच्य व्यापारः स्वीकर्तव्यः। एवमेव धातुसम्बन्धाधिकार प्रत्ययानामपि साधुत्वं, धातुसम्बन्धे ये प्रत्ययाः आगताः भवन्ति तेषां प्रत्ययानामपि साधुत्वं क्रियान्वये एव भवति, व्यापारान्वयित्वे एव साधुत्वं तेषां भवति। कथं? यथा वसन्ददर्श, तत्र धातुसम्बन्धाधिकार प्रत्ययः इति कथनेन धातुसम्बन्धे प्रत्ययाः इति सूत्रं गृहीतव्यं। धातुसम्बन्धे प्रत्ययाः इति सूत्रं यदा गृह्यते तदा तात्पर्यं किम् आगच्छति? उदाहरणमस्ति यथा वसन्ददर्श। वसन्ददर्श इत्यत्र क्रियाद्वयी विद्यते। भूतकालिकं दर्शनमस्ति, वर्तमानकालिकं कालिको वासः। तर्हि भूतकालिकं दर्शनं प्रधानीभूतं तत्र वर्तते, तस्य दर्शनव्यापारस्य प्राधान्यं। यदि प्रधानीभूतव्यापारे यादृशस्य कालस्य प्रतीतिः तर्हि अप्रधानीभूते व्यापारेपि तादृशस्य कालस्य अभावेपि तदुत्तरजायमानः यः प्रत्ययः सः प्रत्ययः प्रधानीभूतव्यापारवृत्तिकालं बोधयति। तस्मात् वसन्ददर्श इत्यत्र वसधातोः यः सत्रिप्रत्ययः सः वर्तमानकाले आगतः, किन्तु अत्र प्रधानीभूतव्यापारः भूतकालिकव्यापारः। तदवृत्ति यः भूतकालः तं कालम् अप्रधानीभूतक्रिया बोधकपदात् जायमानः यः सत्रिप्रत्ययः सः प्रत्ययः तादृशमेव भूतकालं बोधयति। यदि ददर्श इत्यत्र दृशधातोः व्यापारवाचकत्वं न स्यात्
तर्हि व्यापारवाचकत्वाभावात् सत्री प्रत्ययेन उपस्थापितस्य धातुसम्बन्धे प्रत्ययः इति सूत्रेण विहितस्य भूतकालिकव्यापारस्य वासः इत्यस्य भूतकालिके दर्शनव्यापारे तत्र अन्वयः न स्यात् दर्शनरूपव्यापाराभावे। तस्मात् एतस्य वाक्यस्य साधुत्वं कथम् आगच्छेत्? तस्मात् सर्वैः अस्माभिः एवं स्वीकरणीयं यत् प्रधानीभूतव्यापार वृत्ति यः कालः सः तमेव कालम् अप्रधानीभूतव्यापार बोधकधातु पदोत्तर जायमानः प्रत्ययः बोधयति इति कृत्वा तत्र अप्रधानीभूतायाः क्रियायाः प्रधानीभूतक्रियायां तत्र अन्वयो भवति। भूतकालिक वास कर्तृकर्तृकं भूतकालिकं दर्शनम् एवं रीत्या यः बोधः आगच्छति सः बोधः धातु वाच्य व्यापाराभावे न भविष्यति। अतः अवश्यं तत्र धातुवाच्य व्यापारः अस्माभिः स्वीकर्तव्यः। फलमात्रं धात्वर्थः इति कथनेन कार्यं न चलिष्यति। अतएव उक्तं वर्तते संबोधनान्तं कृत्वोऽर्थः कारकं प्रथमोवतिः धातु संबंधाधिकार प्रत्ययः असमस्त नये। तर्हि सप्तमं तावत् तत्त्वमस्ति असमस्त नये इति। एतस्यापि असमस्तस्य नयः इत्यस्य साधुत्वं क्रियायाम् अन्वयो भवति। तर्हि असमस्तस्य नयः इत्यस्य अर्थः कः? यतोहि न ब्राह्मणः ब्राह्मणः इत्यत्रापि समासस्य वैकल्पिकत्वात् अत्रापि असमस्त नये तावद् दृश्यमानो भविष्यति। यदा समासस्य अभावः विकल्पतया तदा असमस्त नये विद्यते। तस्यापि अन्वयः क्रियायां न भवति। तस्य तु अन्वयः ब्राह्मणे भवति। न ब्राह्मणः ब्राह्मणप्रतियोगिकः अभावः ब्राह्मणप्रतियोगिकः भेदः। तर्हि ब्राह्मणप्रतियोगिकः अभावः इति नयर्थस्य अन्वयः ब्राह्मणे आहोषित ब्राह्मणस्य अन्वयः अभावे नयर्थे। तर्हि तत्र क्रियायाम् अन्वयः न दृश्यते। येन प्रतियोगिना सह समासः भवति तस्मिन् प्रतियोगिनि नयर्थस्य अन्वयः तत्र समासस्थले समासविकल्पस्थले दृश्यते। तस्मात् अवश्यं परिभाषणीयं यत् असमस्त नये इत्यस्य साधुत्वं क्रियायाम् अन्वये भवति। तर्हि असमस्त नये इत्यस्य अर्थः कः? समासायोग्यः प्रसज्य प्रतिषेधबोधकः यः नये तस्य नयः साधुत्वं क्रियायाम् एव अन्वयो भवति इति असमस्त नये इत्यस्य तात्पर्यं तावदस्माभिः सर्वैः अवगन्तव्यं। तत्र समासायोग्यः यत्र समासस्य योग्यता एव नास्ति। समासस्य योग्यता क्व भवति? समास योग्यताधायकं तत्त्वं किं? समास योग्यताधायकं तत्त्वं सामर्थ्यं। यत्र सामर्थ्यं तत्रैव समासः। तर्हि यस्य नयः नयर्थस्य वा क्रियायाम् अन्वयः तत्र समासस्य योग्यता एव नास्ति। परस्परं समसमानेन पदार्थेन सह नयर्थस्य अन्वयाभावात्। अतः भूतले घटो नास्ति यदि एवं भूतं वाक्यम् अस्माभिः प्रयुज्यते तर्हि भूतले घटो नास्ति इत्यस्मिन् वाक्ये नयर्थस्य अन्वयः क्रियायां विद्यते। नास्ति अस्ति क्रियायाम् असधातु उपस्थाप्य व्यापारे अन्वयः घटे अन्वयः नास्ति। तर्हि नयर्थस्य घट पदार्थेन सह अन्वयाभावात् अत्र समासस्य योग्यता नास्ति। अतः तस्मात् समासायोग्यः अयं नये विद्यते। एतादृशस्य नयर्थस्य अन्वयः कुत्र भवति? क्रियायामेव भवति। यदि क्रियायामेव अन्वयः तत्र भवति तदा अवश्यं तत्र धातुवाच्य व्यापारः स्वीकर्तव्यः। यदि तत्र धातुवाच्य व्यापारः न स्वीक्रियते तर्हि असमस्तस्य नयर्थस्य अन्वयः क्व भविष्यति? न भविष्यति चेत् तदा भूतले घटो नास्ति एवं भूतानां वाक्यानां सर्वथा असाधुत्वम् आगमिष्यति। अतः अवश्यं धातुवाच्य व्यापारः स्वीकर्तव्यः। इदानीम् इदमपि तत्त्वं विचारणीयं यत् यत्र असमस्त नये भवति तत्र नयर्थस्य अन्वयः क्रियायाम् आहोषित क्रियायाः अन्वयः नयर्थे वा कुत्र करणीयः? घटो नास्ति इति घटकर्तृकसत्ताभावः घटकर्तृका अभाव विशिष्टा सत्ता इति बोधद्वयं तावत् मनसि आगच्छति। घटो नास्ति इति
घटकर्तृक सत्ताभावः अयमपि बोधः। घटकर्तृका अभाव विशिष्टा सत्ता इत्यपि बोधः। तर्हि अनयोर्मध्ये कः बोधः स्वीकर्तव्यः? तदा भगवान् भाष्यकारः समासयोग्यस्य नयर्थस्य अन्वय निरूपण प्रसंगे तैः बहुधा प्रपंचितम्। तत्र विशेषणं वा विशेष्यो वा न्यायतः इत्यवधार्यताम्। न्यायतः यथा भाष्यं, भाष्ये यथा आगतं तदनुसारं तस्य अन्वय विचारः कर्तव्यः। न पचति देवदत्तः तर्हि नयर्थः विशेष्यः विशेषणं विशेषणो वा इति सर्वोपि विचारः न्यायतः कर्तव्यः। तस्मात् कौण्डभट्टः कथयति समासायोग्यस्य नयर्थस्य प्रतियोगिनी अन्वयः। तर्हि प्रतियोगिनी क्रिया विद्यते, क्रियायाम् अन्वयः। विशेषणत्वेनापि अन्वयः भवितुमर्हति, विशेष्यत्वेनापि अन्वयः भवितुमर्हति। यदि विशेष्यत्वेन नयर्थस्य अन्वयः भवति क्रियायां तदा व्यापारमुख्यविशेष्यक शाब्दबोधः यः सिद्धान्तः अस्माभिः निरूपणप्रसङ्गे सर्वत्र स्वीकृतः तस्य सिद्धान्तस्य हानिः भविष्यति। अभावमुख्यविशेष्यकस्य शाब्दबोधस्य प्राप्तिः समागता। सत्ताभावः पाकानुकूलव्यापाराभावः न पचति। विकृत्यनुकूलव्यापाराभावः, तर्हि विकृत्यनुकूलव्यापाराभावः न पचति इत्यस्य वा पदार्थबोधे वाक्यार्थबोधे अभावमुख्यविशेष्यकस्य शाब्दबोधस्य प्रसङ्गः प्राप्तः। तस्मात् कथं वारणीयम् इति विचारप्रसङ्गे तत्र एवं करणीयं यत् प्रतियोगितासम्बन्धेन अभावस्य प्रतियोगी ही कः वर्तते इति अभावस्य प्रतियोगी व्यापारः विद्यते इति। व्यापारः पाकानुकूलव्यापारः विकृत्यनुकूलव्यापारः स्थित्यनुकूलव्यापारः उत्पत्त्यनुकूलव्यापारो वा यत्र कुत्रापि नयपदस्य निवेशः नयर्थस्य प्रवेशः तत्र सर्वत्रापि प्रतियोगिता तावत् क्रियायां भवति, व्यापारे भवति। तत् प्रतियोगिनी व्यापारे नयर्थस्य विशेषणतया अन्वयः प्रतियोगिता संबंधेन। व्यापारस्य विशेष्यत्वं नयर्थस्य विशेषणत्वं। तस्मात् पाकानुकूल व्यापाराभावः इत्यस्य अर्थः पाकानुकूल व्यापारः कथं भूतः अभाव विशिष्टः वैशिष्ट्यञ्च प्रतियोगित्व संसर्गेण इति रीत्या स्वानियोगिकत्व संबंधेन वा स्वमभावः तस्य अनियोगी व्यापारः अनियोगिता व्यापारे अनियोगिकत्वं व्यापारे स्वानियोगिकत्व संसर्गेणापि नयर्थस्य समासायोग्यस्य नयर्थस्य अभावे अन्वयः यदि अंगीक्रियते तदा व्यापारमुख्यविशेष्यकस्य शाब्दबोधस्य हानिः न स्यात् इति कृत्वा तत्र कौण्डभट्टेन संबोधनादि पदार्थानां क्रियान्वये एव साधुत्वं सर्वथा प्रादर्शि साधितं। तस्मात् धातोः क्रियावाचकत्वं व्यापारवाचकत्वं अस्माभिः अवश्यम् अभ्युपेयम्। यदि न स्वीक्रियते तर्हि यानि यानि तत्त्वानि अस्माभिः भवतां पुरतः उपस्थापितानि तेषां सर्वेषां तत्त्वानां बोधः असाधुत्वं सर्वथा प्राप्तं स्यात्। अतः नैयायिकादीनां मीमांसकप्रभृतीनां यानि यानि मतानि सर्वथा तानि मतानि परित्यज्य स्वकीयं रत्नभूतं तत्त्वं शिरोमणिभूतं तत्त्वं सिद्धान्तभूतं तत्त्वं सर्वैरेव अभ्युपेयम् इति सारतत्त्वं तत्र संबोधनाद्यष्टकानां क्रिया अन्वये एव साधुत्वमिति विषयस्य उपरि साधु सारतत्त्वेन संक्षेपेण अध्यापनकार्यं पाठनञ्च अस्माभिः यत्र सम्पादितं। मन्येऽहं सर्वेपि एतस्मिन् विषये ज्ञातवन्तो भवेयुः ज्ञातवन्तः स्युः इति निरूप्य उपस्थितान् सर्वान् धन्यवादान् वितीर्य अत्रैव पाठं समापयामि। धन्यवादाः।